कृष्णा या माघ महिन्याच्या बैमी एकादशीच्या पावन दिवसाचे संपूर्ण भगवद्गीते पारायणाक सत्कड भक्तवृंदाक भागवत पुराण कोंकणी तर्फे नवरतपूर्वक स्वागत करता. कृष्ण परमात्मा स्मरण कोरनु गुरुवंदन कोरनु आयज पारायण आमी सुरू कोरे. मंगळाचरण सांगू काज अमगेलुटा सचिव आशा हेगडे माताजी. हरे कृष्ण माताजी. हरे कृष्ण. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकथांह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरुः श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च. श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं श्रीकृष्ण चैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता विशाखान्वितांश्च. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेशा गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे हरे. हरे कृष्ण. हरे कृष्ण. अनंतानंत धन्यवाद आशा हेगडे माताजी. बारी चंद करून तुम्ही गुरुवंदन रिसाइट केले. शीच मुखार येऊन सावदीव म्हणून निघून घेता. हरे कृष्ण. गीता महात्म्य सांगू का आमगेलो टाजी आसाची अर्जुन राव. हरे कृष्ण. अर्जुन राव म्यूट आसाची. हरे. अथ गीता महात्म्य. गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः. गीताध्ययनशीलस्य प्राणायामपरस्य सन्ति पुंसां जलस्नानं दिने दिने सकृद्गीतां हसि स्नानं संसारमलनाशनं. गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता. भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिसृतं. गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः. पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्. एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्रेव. एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेव. हरे कृष्ण. अनंतानंत धन्यवाद अर्जुन राव. मस्त चंद करून रिसाइट केला देवा. अशी मुखार येऊन सावदीव का. हरे कृष्ण. आता एका अध्यायु अर्जुन विषाद योग सांगू कमगेलुट सची 1 to 5 श्लोक अर्जुन राव. 6 to 10 आशा हेगडे माताजी. 11 हरे कृष्ण. 1 to 5 अर्जुन राव. 6 to 10 श्लोक आशा हेगडे माताजी. 11 to 15 आशलता प्रभु माताजी. 16 to 20 लीला पै माताजी. 21 to 25 धन्या आचार्य. 26 to 30 अचला आचार्य. 31 to 35 कनिका भट्ट. 36 to 41 वैष्णवी भट्ट माताजी.
42 to 47 श्लोक श्यामला कामत माताजी. हरे कृष्णा. अर्जुनराव. स्टक झाले म्हणून अर्जुनराव स्टार्ट करूया. म्यूट आहे सर. अर्जुनराव 1 to 5 श्लोक अनम्यूट करू. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्. पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता. अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः. हरे कृष्णा. युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमि ते. भवान् भीमश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तेस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितं. हरे कृष्ण. हरे कृष्ण. अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य सञ्जयन् हर्षं कुरुरद्ध पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्. शतशङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुदोऽभवत्. ततः श्वेतैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतु. पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्माम्रकोदरः. हरे कृष्ण. हरे कृष्ण. अनंत विजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुदादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः. हरे कृष्ण. हरे कृष्ण. ऋषिकेश
शेषं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत। यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्स्यमानानवेक्षेऽहं य एतत्र समागताः धार्तराष्ट्रास्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति। हरे कृष्ण। हरे कृष्ण। तत्रापश्य स्थितान् पार्थः पितॄन् पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सुखींस्तथा श्वशुराः सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुच्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्त्वा त्यक्तैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। हरे कृष्ण। हरे कृष्णा निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास् तथैव च पितामहा मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतो किं नो मही कृत्य। हरे कृष्ण। हरे कृष्ण। निहत्याधार्तराष्ट्रान् का प्रीति स्यात् जनार्दन पापम् एवाश्रयेद् अस्मान् हत्वैतान् आत्ततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्याप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापाद् अस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नं धर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय जायते संकरः। हरे कृष्ण। श्यामला कामत माता जी।
जॉईन जायनीची कोणी सांगताच बा सांगू कंटिन्यू सांगू का अड्डा कोणी सांगलं अड्डा सांगेच मत कंचे ಶ್ಲೋಕ 41 42 to 47 वरला माताजी. शङ्करो नरकायैव कुलज्ञानाङ्कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेति कुलज्ञानं वर्णसङ्करकारकैः उत्स्यादन्ते जातिधर्म कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो पत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः. कंटिन्यू करू का? हरे कृष्ण. यदिमामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत्. संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सचरं चापं शोकसंविघ्नमानसः. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः. ओम श्री कृष्णार्पणमस्तु. हरे कृष्ण. सगळं आमगे रेग्युलर रिसाइटर्स बाहेर चंद कोणतं मी रिसाइट केलेलं असतं. चरडू आनंद अर्जुन राव धन्य आचार्य अचल आचार्य कनिका पट्ट मस्त मस्त धन्यवाद पेरेंट्स प्रति एकादशी पार्टिसिपेट करता चरडू अशी मुखारी येऊन पार्टिसिपेट करका म्हणून म्हणून घेता. तशीच आमगेला आशा हेगडे माताजी आशलता प्रभू माताजी लीलापाई माताजी वैष्णवी भट माताजी मस्त धन्यवाद भारी चंद कोण रिसाइट केला अशी मुखारी सेवा दिवका म्हणून म्हणून घेता. हरे कृष्ण. आता दोन्ही अध्यायु सांख्य योग सांगू कमगल सची प्रतिभा नायक माताजी तांगेल टीम ब्रह्मावर तक्कोनु. हरे कृष्ण माताजी. आम्ही ब्रह्मावर दाखवून हरे कृष्ण माताजी आम्ही ब्रह्मावर दाखवून प्रतिभा नायक टीम दाखवून द्वितीय सांख्य योग भगवद्गीते प्रस्तुत करता सची कोण कोण लिस्ट सांगता 1 to 6 शांती पै 7 to 12 प्रभा कामत 13 to 18 सुधा कामत 19 to 24 जानकी नायक 25 to 30 रश्मि पै 21 to 36 ज्योति भट्ट 36 to 42 शशिका रेखा पै 43 to 48 प्रभा पै 49 to 54 गायत्री पै 55 to 60 जयंती प्रभु 61 to 63 स्मिता प्रभु 67 to 72 शैला किणी. हरे कृष्णा. ओम श्री कृष्ण परमात्मने नमः. श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. श्रीभगवान् उवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. क्लैब्यमास्मगम पार्थ नैतत्त्वयोपपद्यते. क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन. इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भेक्षेमपीह लोके. हत्वार्थकामांस्तु गुरोनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. न चैतदिद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः. यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्राः. हरे कृष्ण. हरे कृष्ण. कार्पण्यदोषोपहत स्वभावः
पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसा निश्चितं ब्रूमि तन्मे शिष्यस्तेऽहं चादिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमद्रं राज्यं सुराणामपि चाधिपत्यम् यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तम उवाच ऋषिकेशः प्रहसन्निम भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्मशोचस्त्वं प्रज्ञां वादांश भाससे गतासून गतासूञ्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। हरे कृष्ण। हरे कृष्ण। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरा प्राप्तिः धीरस्तत्र न मुह्यति मात्रस्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदः आगमपायिनो नित्यः तांस्ति कश्व भारत यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतात्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टवन्तः त्वनयोस्तस्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यसोक्ता शरीरिणः अनाशीनो प्रमेयस्य तस्मादुद्ध्वस्व भारत। येनं विधिहर्तारं यश्चनं मन्यते हतं बुद्ध्योऽतो न विजानीतो न्यायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् न्यायं भूत्वा भविता वा न भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेद विनाशनं नित्यं येन मजमव्ययम् कदं स पुरुष पार्थ त्वं गाति यति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि नन्यानि संयाति नवानि देहि नैनं चिन्तति शास्त्राणि नैनं दहति पावकः नैषैन्यं यथापो न शोषयति मारुतः अच्छोदेयमाधावोऽयम् अग्नोर्युक्तो शोष एव च नित्यः सर्वगतः प्राणुः अचलोऽयं सनातनः। हरे कृष्ण। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदितैवन्नं नानुशोचितुमर्हसि
अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाभावो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्माद् परिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनानेव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वद्वदति तथैव चान्य आश्चर्यवचेन मान्य शृणोति तत्त्वपेनं वेद न चैव कश्चित् देहि नित्यमवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। हरे कृष्ण। हरे कृष्ण। स्वधर्मविचावेक्ष न विकम्पितुमर्हसि धर्म्याब्धियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यद्रच्छया चोपपन्नं स्वर्गद्वारामपाव्रतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अतच्वेत्तमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः सर्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मत्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादश्च बहून् वदिष्यन्ति तवाहिताः निदन्तस्तव सामर्थ्यं ततो दुःखतरं न किम्। हरे कृष्ण। अवाच्यवादंश्च बहून् नेक्स्ट हतो మాకు 36 కొనమన్నాడు हतो वा प्राप्यसि स्वर्गं चित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा तो विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमश्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धियो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरथा पार्थ नान्यदस्तीति वादिनः। हरे कृष्ण। हरे कृष्ण। कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते
त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनर्थ उदपाने सर्वत्र सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भू मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यों समो भूत्वा समत्वं योग उच्यते। हरे कृष्ण। हरे कृष्ण। दूरेण यं कर्म बुद्धियोगाधनञ्जय बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदास्ति निश्चला समाधवचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत् किम्। हरे कृष्ण। हरे कृष्ण। श्री भगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनैवात्मना तुष्टः स्मितप्रज्ञस्तदोच्यते दुःखेष्टनुद्विग्नमनाः सुखेषु विगतस्त्रः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते या सर्वत्रानपि स्नेहा तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपस्थितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। हरे कृष्ण। हरे कृष्ण। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गत्सजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशे विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धे पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्ति अशान्तस्य कुतः सुखम्। हरे कृष्ण। हरे कृष्ण। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्मादस्य महाबाहो
निग्रहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनिः आपूर्यमाणमचल प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाण भ्रजति ॐ तत्सत् इति श्रीमद्भगवद्गीतास्तु उपनिषास्तु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण। ಹರೇ ಕೃಷ್ಣ. ಸಕ್ಕಡ ಜನ ಬಾರಿ ಚಂದಕೊಂಡ್ರೆ ಸೈಡ್ ಕೆಲ್ಲ ಸರ್ ಬ್ರಹ್ಮಾವರ್ಮ मस्त धन्यवाद. श्री प्रति एकादशी वंशावधी कमंडन घेता आज खुशी दिसल्या विद्याशिली नवीची फर्स्ट टाइम यूज दिसता खुशी दिसता कुळा ब्रह्मावर तकून वाडीची ಎಲ್ಲಾರಿ कुळार इलारी आणि येऊन पार्टिसिपेट करता असची मस्त खुशी दिसता. धन्यवाद विद्या. हरे कृष्ण. आज आमका दोन्ही अध्याय ब्रह्मावर टीमाक तुम्ही दिलेल्या धन्यवाद. आणि आम्ही अशीच प्रति एकादशीक तुमगेल्या एद्राकर आपण बैसून घेनो एक भगवद्गीता पारायण एक अध्याय पारायण करूक तुम्ही आमका अवकाश दिल्यासाठी ताका मस्त मस्त धन्यवाद. आमका हे पुण्य कर्मांत एक भाग घेवच्याक तुम्ही अवकाश दिल्यासाठी मस्त धन्यवाद. आज आमगे लिस्ट हेकडे तेकडे नाव पुरा हेकड तेकड जाल्ले याच्यावर अशी तुम्ही सांगला म्हणके 9 मेंबर एकले आमका मेळ्ळी. आमगेली इचे गावची विद्या अंकोला विद्या तशी तशी अवकाश आमका तितले जनांक आम्ही घेऊन गेलो एक एक पुरा जनांक हाजे पुण्य मेळ्ळा म्हणून सांगून आम्ही एक प्रयत्न करतासाठी तुम्ही बाई आमका अवकाश दितासाठी अनंत अनंत धन्यवाद. मेळ्ळे. हरे कृष्ण माताजी. हरे कृष्ण. धन्यवाद. श्री प्रति एकादशी म्हणून तुम्ही पाठ घेऊ का. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण. तिन्ही अध्याय यावची पुढे आज आमगेल उठासाची जपा टॉक दिवसाक वैष्णव. हरे कृष्ण माताजी. हरे कृष्ण. दंडवत प्रणाम माताजी. सगळ्या भक्तवृंदातर्फे तुमचं हृदयपूर्वक स्वागत. हरे कृष्ण. हरे कृष्ण माताजी. मस्त मस्त धन्यवाद. कसं की एक सांगू प्रयत्न करता योगी तस्की ना की गोतना. हरे कृष्ण. उपस्थित असलेले पूर्ण वैष्णवांक सादर प्रणाम करता. तसेच अनेक गुरु हरिवंदन करता. हरे कृष्ण. ओम नमो भगवते वासुदेवाय. अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादि पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्ण. पूर्ण जनरांची स्वागत करतो आपण. आज आम्ही जपा टॉक तुम्ही ऐकलेलीची तुमच्या सगळ्यांक गुर्तशिल्लेची पप्पा सांगू प्रयत्न करता. इथं म्हळ्यार आता आमगेले कलिकारांतू जेन्ना हुडगा सुणे सांगेल मना उच्च उणे सोपा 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 सांगल्यार मात्र मना वता. 3 वेळ सांगता की सत्यम सत्यम पुनः सत्यम तशी तशी आज हांव एक शिक्षाष्टक श्लोक सांगून जपाटवाक प्रारंभ करता. श्री चैतन्य महाप्रभूने तांगे शिक्षाष्टका भितर सांगिल्लें आसा नयनम गलदश्रुधारया
वदनं गद्गदारुद्धया गिरा पुलकेर्विचितं वपुः कदा तव नाम ग्रहणे भविष्यति. ಹಂಗ ಶ್ರೀ ಶ್ರೀ ಚೈತನ್ಯ ಮಹಾಪ್ರಭು ಕೃಷ್ಣಾಲ ನಿಮ್ಗೆ ತರ್ಸಜಿ ಕಿ ತುಗ್ಗೆಲ್ ನಾಮಸ್ಮರಣ ಕರ್ತ ನಮಗೆ ದೊಳ ಅಂದುಕೊನು ಕೆದ್ದನ್ ಉದ್ದ ಎತ್ತಲ್ದವ ಮಿಗೆಲೆ ರೋಮಾಂಚ ಮಕ್ಕ ಕೆದ್ದನ್ ದತ್ತಲೆ आणि मिगेल कंठ केद्द गद्गद दत्तले म्हणून चैतन्य महाप्रभू निमगी तसच. आता आमगेल मागीर कसं पाडू नेव तशी चैतन्य महाप्रभून हे कलिकाराक आमकां दिल्लेलें आसता हे हरे कृष्णा महामंत्र. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. श्रीकृष्ण चैतन्य महाप्रभून आमकां हे महामंत्र कसले दिला. हे बद्ध जीवांक अंग दुखून गोलोकाक आपणोरूक सुलभ वाट त्यांनी आमकां दाखोवन दिल्लेलें आसा. त्यांनी आमकां इतली सुलभ वाट सांगला म्हळ्यार खाली एक नाम संकीर्तन करून आम्ही देवालय गोलोकाक आम्ही उचूयत आम्ही मन कोरका सुरेख न्हय. आता काल आमगेले बेसिक्स ऑफ भगवद्गीतान भितरी स्पीकर जावन येयले प्रभुजीन सांगिल्लें आसा की पाप पुण्य दोन्हीकय कर्मबंधन आसा. ते निवारण जावका जाल्यार कसं कोरका हरिनाम उच्चारण कोरका आणि भक्त सेवे कोरका. हाजे निमित्त मात्र आम्ही गोलोका वचाक साध्य आसा. आमगे सर्व पाप हरिनाम कान घालता म्हूण तांणी सांगिल्लें आसा. बरे एक हरिनामान आम्ही हरे कृष्णा ते बरे एक आम्ही हरिनाम सांगून आमगेले पापाक प्रायश्चित्त करून घेवीत म्हणून कालचे क्लासांत प्रभुजीन आमकां सांगिल्लें आसा. चैतन्य महाप्रभूने तशीच आमकां दिल्लेलें आसा गोलोकेर प्रेमधन हरिनाम संकीर्तन. हे आमकां हरेर नाम इव केवलम. आता हे हरिनामाचे वैशिष्ट्या विषय आणि हे कितले उत्तम जावन आसा. पवर ऑफ हरिनाम हे भगवद्गीतेन कशी आम्ही ऐकले नव्हे. सततम कीर्तयन्तो माम मय्येव मन आदस्व हे पुरो ऐकल्याचे. भागवतांतुले ಕೆಲವು ಶ್ಲೋಕ सांगून सांगूक प्रयत्न करता. भागवता भितर कितले कडेन हरिनाम जपाचे इंपॉर्टन्स सांगिल्लें आसा. आता 8 कॅन्टो 23 अध्याय 16 श्लोक आसा. हे श्लोक अशे आसा मंत्र तंत्र चिद्रम देश काल कालार्ह वस्तुतः सर्वं करोति निश्चिद्रम अनुसंकीर्तितः तव. म्हळ्यार आम्ही मंत्र उच्चारण करतना नियंत्रक तत्व आम्ही पालन करतना मस्त लोप दोष पुरा आशा पुरो जाल्यार आम्ही हरिनाम उच्चारण केलेले निमित्त हे पुरा अपराध आमगेले माफ जाता म्हणून हे श्लोका भितर सांगला. आम्ही कितली लायकनातले दुड्ड खर्चून तो होमू ओ होमू याग यज्ञ पुरा कुडचे बदलाक भगवंताल नाम संकीर्तन कोरका म्हणून श्रील जीव गोस्वामी सांगताचे. आणि आम्ही हे सगळं करतना आमगेल निमित्त मस्त सकडी अपराध जाता. एक तो मंत्र उच्चारणे भितरी उंच नीच जाता आणि मन आम्ही तर एका वेळा कसकसल भावन येता. आणि तशीच यात्रा करतना आम्ही मस्त सकडी चूक करताची. देवस्थाना भितर कितली चूक करताची. भक्ताल संघा भितर असताना वैष्णव अपराध करताची. तशीच परमात्माक प्रसाद करतनाय आमगेल निमित्त चूक जाता. आणि डीटी सेवा करतना क्लीन करतना ड्रेस करतना अलंकार करतना तेन्ना केलो आमगेल करान तप्पू जावच्या पुरो जाल्यार ताका पुरा एकच परिहार कसो म्हळ्यार हरिनाम संकीर्तने. तशीच अनेक श्लोक भागवतांत आसा. 3 कॅन्टो 33 ಚಾಪ್ಟರ್ 6th ಶ್ಲೋಕ ಅಂತೂ ಕಪಿಲ ಮಹರ್ಷಿಲಾಗಿ ತಗೆಲಮ್ಮ ದೇವಹೂತಿ ನಿಮ್ಗಿತ की हरिनामांत श्रेष्ठ मग सांगका म्हणून त्यांना कपिल महर्षी सांगताची
यन्नाम श्रवणानुकीर्तनात् यत् प्रवणात् यत् स्मरणादपि क्वचित् श्वादोऽपि सद्य सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात्. हाजेर तुका कशें म्हळ्यारी देवोत्तम परमपुरुषाले पुण्य नाम एक वेळ उच्चारण केल्यारी तशींच नाम संकीर्तन कोण करतकी, लीलाश्रवण कोण करतकी, देवाक एक नमस्कार घालतकी आणि देवा स्मरण कोण करता तो मनीस एक चांडाला कुला तरी जन्म घेतल्यारी तो एक ब्राह्मण जावच्याक योग्य जावन आस म्हणून कपिल महर्षी देवहूतीक सांगता. आणि तो मनीस वैदिक यज्ञ करूक अर्ह जावन आस ताका योगी तेत्ता म्हणून कपिल महर्षी देवहूतीक सांगता. तशींच आमी आतां मस्त जन आमगेले टिमा भितरी भागवत पुराण कोंकणीतू आमी जप करताची श्रद्धेन करताची. आता सो आमी पुरो जप करता म्हळ्यार आमी भक्ती सेवे केला म्हणल्याक आणि आमी मस्त सकडी तीर्थक्षेत्राक गेल्ल्यांची तीर्थ नदी भितरी स्नान केला या पुरा केल्लेले निमित्त आमकां जप करच्याक मन येता आस बुद्धी येता आस अशें म्हणून आनी तूं सांगताचे. ते कशें जाता म्हळ्यार ताका एक एग्जाम्पल कशें जालें. एक वकील आसा एक डॉक्टर आसा म्हणलें तुया. तो वकील डॉक्टर जावका जाल्यार तो 10th क्लास पास करका तशी 12th क्लास पास करका केलो पुरो एग्जाम्स दिवका कॉलेजा भितर 4-5 वर्स शिकूका ताजे नंतर तो वकील डॉक्टर अशें सगळें जाता. तशींच आमी हे सगळे भक्ती सेवे केला देखून आमकां हे जप करूंक मन येता म्हणून तातूं भितर सांगतात. तशींच मागीर भागवतांत अनेक श्लोक सांगता. तांचे अध्याय तांचे कॅन्टो 14 अध्याय 58 श्लोक. समाश्रिताये पद पल्लव प्लवम महत्पदम पुण्य यशो मुरारे भवांबुधीर वत्स पदम परम पदम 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 यद विपदा न तेषाम. म्हळ्यार देवाले पादकमल मात्र आमकां एक मात्र आश्रय शेल्टर हे सोडल्यार आमकां हे संसार सागरा भितरी पार जावंक जाल्यार विंगड कसले ना. आणि भौतिक जगत्याचे प्रॉब्लेम हांव सॉल्व करता म्हणून आमी लिखचे इम्पॉसिबल. परमात्मान आमकां कृपा दाखयल्यार मात्र आमी हे करूं साध्य आसची जप करूं साध्य आसची भक्ती सेवे करूं साध्य सगळे तागेली कृपा जावका. तागेली कृपा जावंक जाल्यार कसं करका आमी ताका प्रसन्न करका. ताका प्रसन्न करका जाल्यार एक उपाय कसो म्हळ्यार तागेले हरिनामाचे आमी उच्चारण करका मनान करका हृदयपूर्वक जावन करका. आणि जप करूंक आमी सकाळी स्टार्ट करतना आमकां देवा कशी खुश करका म्हणल्यार मन आमी तरी येवन आमगेलें मन तागेले चरण कमल आमी तरी दवरून घेवन आमी जप करूंक प्रारंभ करका. आणि जप करता आसतना आमगेले मना वयर आमी ध्यान दिवका की मन आमगेलें खंय वता म्हणून वता एकडे तकडे मस्त सगळे आसा आमकां आमगेले फुडले जल्माचे हे कॉन्शियस आमी तर पुरा आसा आमी केल्लेले पुरा. तशें आमी तें मन धांवता एकडे तकडे जाल्यार ताका तवळी तांडून हाडून ते देवाल पांयमुळाक घालून आमी जप करता. अशी आमी जप करतना आमी हरिनाम जपान आमगेले अंतकरण शुद्ध जाता आणि आमी आमगेले अनर्थ पुरा निवारण जाता. तशी ते चेतो दर्पण मार्जनम भव महादावाग्नि निर्वापणम म्हणून म्हणलेलें आसा शिक्षाष्टका भितर. हे भव महादावाग्नि आमगे संसार दावाग्नि आमी तुकून पार जावका जाल्यार आमकां हरिनाम मात्र एक आश्रय शेल्टर म्हणून हांव सांगता. आनी आमी तुमगे लागीं सगळ्या लागीं म्हाका अशी जप आमी श्रद्धी देव म्हणून आशीर्वाद निमगून घेवन म्हगेले 2 उतरां हांगा समाप्त करता. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण माताजी. हरे कृष्ण. हरे कृष्ण माताजी. अनंत अनंत धन्यवाद माताजी. आज तुम्ही हरिनामाचे वैशिष्ट्य आमकां सांगून दिले. प्रति वेळा जपाटोक ऐकताना आमकां सगळ्या जणांक एक
ऐकूं म्हण दिसता आदी तुमगेले तशीची वरिष्ठ वैष्णव तोंडा दाखोवन एक जपाटोक ऐकूचे आमकां सगळ जनाक एक इन्स्पिरेशन माताजी. हरे कृष्ण. मस्त मस्त धन्यवाद. भागवत पुराण कोंकणी तर्फे तुमकां पूर्वक धन्यवाद सांगता. हरे कृष्ण माताजी. हरे कृष्ण. म्हाका ऑपॉर्च्युनिटी दिलेल्याक भागवत पुराण कोंकणी टीमाक मस्त मस्त धन्यवाद सांगूक इच्छुकता. हरे कृष्ण माताजी. हरे कृष्ण. जपा ಬಗ್ಗೆ मैकलीची आता एक राउंड हरे कृष्ण महामंत्र जप करे आम्ही. आज आमगे लोटासाची दिव्या देसाई माताजी. हरे कृष्ण माताजी. हरे कृष्ण माताजी. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण कृष्णा कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम
राम राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे,
हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा, श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा. कोंकणी भागवत पुराण कोंकणी टीमान म्हाका अवकाश दिल्याक भरती धन्यवाद. हरे कृष्णा. हरे कृष्णा. अनंतानंत धन्यवाद माताजी. स्पष्ट जावन इतले चंद कोण हरे कृष्णा महामंत्र तुमगेलो सांगू काम काय मस्त खुशी झाले. मस्त मस्त धन्यवाद. एनी टाइम खंयची सेवा आसता तुम्ही रेडी असताची. मस्त मस्त धन्यवाद माताजी. हरे कृष्णा. हरे कृष्णा माताजी. हरे कृष्णा. आता तिन्ही अध्याय कर्मयोग संघ कमगेलुट आज असाची 1 to 5 श्लोक वैभवी नायक, 6 to 10 वेदांत नायक, 11 to 15 श्लोक गिरिजाराव माताजी, 16 to 20 विद्याकिणी माताजी, 21 to 25 स्वाति शणै माताजी, 26 to 30 सुप्रिया भट माताजी, 31 to 35 श्लोक सुगुणा भट माताजी, 36 to 40 पार्वती कामत माताजी, 41 to 43 श्लोक दिव्या देसाई माताजी. हरे कृष्णा. वैभवी. ओम श्री कृष्ण परम ब्रह्मणे नमः. श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः. अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव. व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्. श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ. ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः. हरे कृष्ण. हरे कृष्ण. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थानि मूढात्मा मिथ्याचारः स उच्यते.
यस्त्वन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोस्त्विष्टकामधुक। हरे कृष्ण। हरे कृष्ण। देवान्यावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्त श्रेयः परमवाप्यथ इष्टानोगानि देवा दास्यन्ते यज्ञभावितः तैर्दत्तान प्रदायेभ्यो यो भुङ्क्ते तेन एव सः यज्ञाशिष्टसिनः सन्तो मुच्यन्ते सर्वकिल्मिषे भुजन्ते ते त्वगा पापा ये पचान्त्यात्मकारणा अन्याद्भवति भूतानि पर्जन्यादन्न संभवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्माद् वर्गतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम्। हरे कृष्ण। हरे कृष्ण। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरीन्द्रिया रामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तस्तमानवः आत्मनेव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्त सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मैनैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि संपश्यन् कर्तुमर्हसि। हरे कृष्ण। हरे कृष्ण। यद्यद् आचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पार्थास्ति कौन्ते कर्तव्यं त्रिषु लोकेषु किंचन नानावाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि हि अहं न वर्तेयं जातु कर्मणि अतीन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम् इमा प्रजाः सक्ताः कर्मणि अविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तश्चिकीर्षुर्लोकसंग्रहम्। हरे कृष्ण। हरे कृष्ण। न बुद्धिभेदं जानयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणगुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नाविदो मन्दान् कृत्स्ना विना विचालयेत्।
मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगत ज्वरः। हरे कृष्ण। हरे कृष्ण। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयो न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः परधर्मात् सनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह। हरे कृष्ण। हरे कृष्ण। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापैश्चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येन मिह वैरिणम्। धूमेनाव्रियते वह्निर् यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनो बुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। हरे कृष्ण। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं व्रजहीहेनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाभावो कामरूपं दुरासदम्। ॐ तत्स इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे कृष्ण. सत्कड माताजीन ಬಾರಿ ಚಂದ ರಿಸೈಟ್ ವೈಭವಿ ನಾಯಕ ವೇದಾಂತ್ ನಾಯಕ मस्त धन्यवाद. चरडवांक बारी चंद रिसाइट केला. प्रति एकादशी सेवा दिताची अशी मुखारी येऊका तशीची गिरिजाराव माताजी आमगे विद्याकिणी माताजी प्रति एकादशी रेग्युलर रिसाइट असते. प्रति एकादशी येऊका म्हणून मग घेतला बारी चंद रिसाइट केला. तशीची स्वाती शेणे आणि सुप्रिया भट माताजी बहिणी त्यांनी प्रति एकादशी येताची एकल्या मेसेज घाला परत ऑक्जन येताची मस्त खुशी दिसता. मस्त धन्यवाद माताजी. फार चंद रिसाइट केला. तशी सुगुणा भट माताजी पार्वती कामत माताजी आणि दिव्या देसाई माताजी तुम्ही सगळे जणांनी बारी चंद रिसाइट केला. प्रति एकादशी एक मेसेज घालची बिता रिप्लाय करून तुम्ही येताची मस्त मस्त धन्यवाद. हरे कृष्ण. आता 4 अध्याय सांगू कामगेल विटासाची आजी डॉक्टर सीवी कामत प्रभूजी अंतंगेल टीम. हरे कृष्ण प्रभु. हरे कृष्ण. हरे कृष्ण. अम्यत 4 चॅप्टर सांगता सची सोबमाई 1 to 6 म्हणता रामनाथ राव 7 to 12
Kinimamu 13 to 18, Kinimai 19 to 24, Anjali Kamath 25 to 30, Ashaka 31 to 36, Sandhya Kamath 37 to 42. Over to Submai. हरे कृष्णा। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवान् उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तपा। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। हरे कृष्णा। हरे कृष्ण। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोध मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। हरे कृष्ण। हरे कृष्ण। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृह इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् वक्तम् पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोच्यक्तगोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पठ्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्य कर्म कृत। हरे कृष्ण। हरे यस्य सर्वे समारम्भाः कामसङ्कल्पविवर्जितः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं मुदः। त्यक्त्वा कर्मफलासक्तं नित्यतृप्तो निराश्रयः कर्मण्यः प्रवृत्तोऽपि नैव किञ्चित् क्रोधि सः निराशीर्यत सिद्धात्मा त्यक्त्वा सर्वपरिग्रहः
शारीरं केवलं कर्म कुर्वां नाप्नोति किल्पिषम् यदृश्यलाभसन्तुष्टा द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृतौ वापि न निबध्यते गतः सङ्कष्ट मुक्तस्य ज्ञानवस्थितसेदस यज्ञाय श्रदा कर्म सर्मक्रमम् प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेने गन्धव्यं कर्म कर्म समाधिनः। हरे कृष्णा। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञा अपरे यज्ञं यज्ञेनैवोपजुहति श्रोत्रादीनीन्द्रियाणानै संयमाग्निषु जुहति शब्दादीन्विषयानन्ये इन्द्रियाग्निषु जुहति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमो जुहति ज्ञानदीपिते द्रव्ययज्ञातपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञाश्च यतय समाजव्रतः आपाने जुहति प्राणं प्राणे पानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपरायणम् अपरे नियताहारा प्राणान् प्राणेषु जुह्यति सर्वेप्यते यज्ञविदः यज्ञकपित्तकल्मषः। हरे कृष्ण। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानै ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव व्रजिनं सन्तरिष्यसि। हरे कृष्ण। हरे कृष्ण। यथैदांसि समिद्धोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यसक्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं रत्स्नं ज्ञानासिनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम
चतुर्थोऽध्यायः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. हरे कृष्ण आमगे टीमान पुरे चांगुंड मडले बारे धन्यवाद आमगे टीमाक मग भागवत पुराण कोंकणी टीम आमका प्रतिपंत आमगे निमगे चॅप्टर दिताची तांक पुरे आमगे धन्यवाद. विद्या माताजी, भारती माताजी आणि माया माताजी का धन्यवाद. गॉड ब्लेस यू ऑल. थैंक यू वेरी मच. हरे कृष्ण. अनंत ಧನ್ಯವಾದ ಪ್ರಭುಜಿ. ಪ್ರತಿ ಏಕಾದಶಿ ಒಂದು ಮೇಷಿ ಸೇವೆ ದಿತ್ತ ಸಚಿ ಸತ್ಕರ್ ಜನ ಬಾರಿ ಚಂದ ಕೊಂಡು ಸೈಡ್ ಕೆಲೆಲ್ಲ ಸ ಅಶಿ ಮುಖಾರಿ ಯೋಕಂ ನಿಮ್ಮನ್ ಗೆತ್ತ. ಹರೆ ಕೃಷ್ಣ. ಅತ್ ಪಂಚಾಧ್ಯಾಯ ಸಂಘ ಕಾಜ ಅಮ್ಗೆಲ್ ಉಟ್ಟ ಸಚಿ ಪೂರ್ಣಿಮಾ ಕೃಷ್ಣಮೂರ್ತಿ ಮಾತಾಜಿ ತಂಗಲ್ ಟೀಮ. ಹರೆ ಕೃಷ್ಣ ಮಾತಾಜಿ. हरे कृष्ण माताजी. हरे कृष्ण. ओम नमो भगवते वासुदेवाय. अथ पंचमोऽध्याय कर्म संन्यास योगः. श्री अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संसदि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्. श्री भगवान उवाच यो संन्यास कर्म योगं च निःश्रेयसकरौ भव तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते. ध्येयः नित्यसंन्यासी येन द्वेषेण काङ्क्षति. निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः. एकमप्यास्थितः सम्यक् उभयोर्विन्दते. यः साङ्ख्ये प्राप्यते तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. संन्यासस्तु महाबाहो दुःखमाप्तो मयोगतः. योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः. सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते. हरे कृष्ण. नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्भसा. कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये. युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्. अयुक्तः कामकारेण फले सक्तो निबध्यते. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी. नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः. न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते. नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः. अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः.
हरे कृष्ण हरे कृष्ण ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियान् स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः स सुखी नरः योऽन्तसुखोऽन्तरारामः तथान्तर्ज्योतिर्भयः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। हरे कृष्ण। हरे कृष्ण कामक्रोध विमुक्तात्मा यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनः स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवो प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्ण। हरे कृष्ण ಅನಂತಾನಂತ ಧನ್ಯವಾದ ಮಾತಾಜಿ ಚರಣ ಪಳ್ಳೆ ತಮ್ಗೆ ಎಲ್ರ ಮಸ್ತ್ ಅಜ್ಮಾಕ್ಷಿ ಮಸ್ತ್ ಖುಷಿ ದಿಸ್ತಾ ಮಸ್ತ್ ಮಸ್ತ್ ಧನ್ಯವಾದ ಪಾರಿ ಚಂದಕೊಂಡ್ರಿ ಸೈಟ್ ಕೆಲ್ಲ ಶ್ರೀ ಮುಖಾರಿ ಎಂ ಸಾವದಿ ಕಮಂಡಿ ಮನ್ಗೆತ್ ಮಾತಾಜಿ ಹರಿ ಕೃಷ್ಣ ಹರೆ ಕೃಷ್ಣ. ಅತ್ತ ಸಂಚೆ ಅಧ್ಯಾಯೋ ಆತ್ಮ ಸಂಯಮ ಯೋಗ ಸಂಘ ಕಮ್ಗೆಲ್ ಟಸಜಿ ಹರಿ ಕ್ರಿಸ್ ಜಯ ಗೌರಾಂಗಿ ಮಾತಾಜಿನಿ ತಂಗೆಲ್ ಟೀಮ ಹರಿ ಕೃಷ್ಣ ಮಾತಾಜಿ हरे कृष्ण गीता सांगा बा हा आजी संचे चॅप्टर पठण करू तासचे 1-5 ताय विजया भट माताजी 6-10 ताय अन्नपूर्णा पै माताजी 11-15 ताय शोभा नायक माताजी 16-20 ताय सीता लक्ष्मी माताजी 21-25 ताय शेखर करांजे प्रभुजी
26 दुगुण 30 आहे राधा नायक माताजी. 31 दुगुण 36 आहे शुभा भट माताजी. 37 दुगुण 40 आहे भक्त अंश. 41 दुगुण 44 आहे बालकृष्ण नायक प्रभुजी. आणि 45 दुगुण 47 गौरांगी माताजी. जया गौरांगी माताजी. ओव्हर टू यू विजया भट माताजी. हरे कृष्णा. विजया भट माताजी. जॉईन जाईन इचकी म्हणू. हरे कृष्णा नाव सांगता. ओम नमो हा. भगवते वासुदेवाय. ओम. अथ षष्ठोऽध्यायः ध्यानयोगः. श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरर्गिर्न चाक्रियः. यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव. न ह्यसंन्यस्तसङ्कल्पो योगी भवति कश्चन. आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते. योगारूढस्य तस्यैव शमः कारणमुच्यते. यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते. उद्धरेदात्मनात्मानम् आत्मानम् अवसादयेत्. आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः. हरे कृष्णा. हरे कृष्णा. बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्. जितात्मनः प्रशान्तस्य परमात्मा समाहितः. शीतोष्णसुखदुःखेषु तथा मानापमानयोः. ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः. युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः. सुरन्मित्रायुर्दासीनं मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते. योगी युञ्जीत सततम् आत्मानं रहसि स्थितः. एकाकीयत चित्तात्मा निराशीरपरिग्रह. हरे कृष्णा. हरे कृष्णा. शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः. नात्युच्चित्तं नातिनीचं चैलाजिन कुशोत्तरम्. तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः. उपविश्वासने यज्ञ उद्योगमात्मविशुद्धये. समं काय शिरोग्रीवं धारयन् चलं स्थिरः. सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्. प्रशान्तात्मा विगतभि ब्रह्मचारी व्रते स्थितः. मनः संयम्य मच्चित्तो युक्त आसीत मत्परः. युञ्जन्नेवं सदात्मानं योगी नियतमानसः. शान्तिं निर्वाणपरमं मत्संस्थामधिगच्छति. हरे कृष्णा. हरे कृष्णा. ज्ञातश्नतस्तु योगेऽस्मिन् चैकान्तमनुशत्नतः. न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन. युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः. यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते. निःस्पृहः सर्वकामेभ्यो युक्त युच्यते तदा. यथा दीपो निवातस्थो नेघन्ते सोपमानस्मृता. योगिनो यतचित्तस्य युजन्ते योगमात्मनः. यत्रो परमते चित्तं निरुद्धं योगसेवया. यत्र चैवात्मनामात्मन् पश्यन्नात्मनि तुष्यति. हरे कृष्ण. हरे कृष्ण. सुखम आत्यंतिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः.
यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुन्नापि विचाल्यते तं विद्या दुःख संयोग वियोगं तं विद्य दुःख संयोग वियोगं योग संयुतम् सनिश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामां त्यक्त्वा सर्वान् अशेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किंचिद अपि चिंतयेत्। हरे कृष्ण। राधा नाईक माताजी। हरे कृष्णा। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैत्य वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं कल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म स्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतास्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। हरे कृष्ण। हरे कृष्णा। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वात् स्थितं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाति बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाभावो मनो दुर्निग्रहं चलम् अभ्यासयेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमशेषतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धि कारं गतिं कृष्ण गच्छति। हरे कृष्ण। हरे कृष्ण। कच्चिन्नो विप्रस्तश्चिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमुतो ब्रह्मणः एतन्मे संशय कृष्ण चेतुं मनस्य शतः पतन्यः संशयस्यास्य चेतान उपपद्यते। श्रीभगवानुवाच पार्थ नैवेन मुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। पाप पुण्य कृतां लोकानो शुद्धा शाश्वती समाः शुचीनां श्रीमतां गेह योगभ्रष्टः विजायते अथवा योगिनेव कुले भवति धीमताम् एतद् बुद्धि दुर्लभरतं लोके जन्म यदि कृशम् तत्रन्तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः
संसिद्धौ कुरुनन्दनः पूर्वाभ्यासेन तेनैव ह्रियते हव्यशोऽपि जिज्ञासुरूपि योगस्य शब्द ब्रह्मार्ति वर्तते। हरे कृष्णा। हरे कृष्णा। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। श्रीकृष्णार्पणमस्तु। हरे कृष्ण। आज पठण केलेले पूर जनांक मस्त मस्ती धन्यवाद सगळ्यांना लायक कोण सांगला आणि आमगेले बाबान बारी चंद कोण सांगला आजी आणि म्हाका सध्या म्हणचे बालकृष्ण नाईक प्रभूजी आणि शेखर करांजे प्रभूजी तुम्ही अशीची प्रति एकादशी येऊन सेव देव का. हरे कृष्ण. ಹರೇ ಕೃಷ್ಣ. ಅನಂತ ಧನ್ಯವಾದ ಮಾತಾಜಿ. ಸಕ್ಕಡ ನಾನು ಬಾರಿ ಚಂದ ಕೊಂಡು ರಿಸೈಡ್ ಕೇಳ ಖುಷಿ ದಿಸ್ತಾ ಸಣ್ಣ ಚಂಡು ಒಂದಕ್ಕೊಂದು ಮಲ್ಗಡ್ಪಸನು ಪ್ರಭುಜಿ ಅಸ ತುಂಗ ಟೀಮ್ ಅಂತು ಶ್ರೀಮು ಕಾರ್ಯಂ ಸೇವದಿ ಕಮಣ್ಣ ಮುಂಗೆತ್ತ. ಹರೇ ಕೃಷ್ಣ. हरे कृष्ण. धन्यवाद माताजी. हरे कृष्ण. थोडे अनाउन्समेंट असा. बेसिक्स ऑफ भगवद्गीता सेशन चलता असा तुमका सगळ्यांक गोत असा. सोमार बुधवार आणि शुक्रार पराक फ्रायडे 30th January 8:15 PM इंडिया टाइम. टॉपिक असा इंडिव्हिज्युअल अँड कलेक्टिव्ह कर्म म्हणून. स्पीकर असा त्या दिवस हर ग्रेस ब्रजप्रेमी माताजी. सगळ जणांनी सेशन अटेंड जावका म्हणून निमून घेता. अशी तुमका संडे जपा सेशन असा सकाळी ताजे ಬಗ್ಗೆ चड डिटेल जावक जाल्यार तुम्ही शिल्पा हेगडे माताजी कॉन्टॅक्ट करूं. प्रति शनिवार श्रीला प्रभुपाद लीलामृत सेशन असा 7:30 PM कोणाक प्रभुपाद कीर्तन सांगू इंटरेस्ट असा जो अँकरिंग करचा इंटरेस्ट असा तांणी राजेश्वरी राव माताजी कॉन्टॅक्ट करूं. तशीच नेक्स्ट एकादशी असा विजय एकादशी संपूर्ण भगवद्गीते पारायण असा 1 to 6 चॅप्टर तुमका सांगू इच्छा असला तुम्ही हर ग्रेस विनोदवाणी माताजी कॉन्टॅक्ट करूं. 7 to 12 म्हाका कॉन्टॅक्ट करूं. तशीच 13 to 18 चॅप्टर माया नायक माताजी तुम्ही कॉन्टॅक्ट करूं. नेक्स्ट वैष्णव भजन संधी असा 5th February थर्सडे 8:30 PM थीम असा नित्यानंद त्रयोदशी स्पेशल म्हणून पुरा स्लॉट फिल जाला. हे सेशन तुम्ही सगळे जणांनी अटेंड जावनाचे एक हें घेवका म्हणून निमून घेता. लाभ घेवका म्हणून सगळे सेशन अटेंड जावका म्हणून निमून घेता. हरे कृष्णा. ओव्हर टू यू माया नायक माताजी. हरे कृष्ण. मस्त मस्त ಧನ್ಯವಾದ भारती माताजी. सगळ्यांनी येदोळते भारी चंद कोण रिसाइट केलेलं असं. आता मी 7था चॅप्टर मुखार सुना. 7था चॅप्टर असं ज्ञान विज्ञान योग. त्या म्हणच्या येतची राजेश्वरी राव माताजी आणि तांगेल टीम. ओव्हर टू यू राजेश्वरी राव माताजी. हरे कृष्णा. हरे कृष्णा. आज जया एकादशी भगवद्गीते पारायण आमी 7th चॅप्टर वाजू आम्ही कासरगोडाचं कोण येत असे ती पारायण करतली. ज्योतिपै माताजी 1 to 5, प्रतिभापै माताजी 6 to 8, राजेश्वरी राव माताजी 9 to 10, ज्योति शेणै माताजी 11 to 15, अनुपमा शेणै माताजी 16 to 20, गीता आर शेणै हावांची 21 to 25, गीता ए शेणै माताजी 26 to 30. ज्योतिपै स्टार्ट करे. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ 7मोऽध्यायः ज्ञानविज्ञानयोगः. श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्य शेषतः
यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। हरे कृष्ण। एतद्योनीनि भूतानि सर्वाणि इत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं नृषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। हरे कृष्ण। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभा ये चैव सात्विका भावाः राजसास्तामसाच्चये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया प्रहृतः ज्ञानाः आसुरं भावमाश्रिताः। हरे कृष्ण। चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभा तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानावान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैहृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया। हरे कृष्ण। यो यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि
अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। हरे कृष्ण। नेक्स्ट गीता। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्णार्पणमस्तु। हरे कृष्ण। आज हंतो भाग घेतले पुराजनान लाय कोण काय चुकीनाशी चंद कोण पारायण केला तांकाय आणि पारायण करूक आमका अवकाश दिलेले भागवत पुराण कोंकणी वेदिके काही आमगेल मस्त मस्त धन्यवाद। हरे कृष्ण। हरे कृष्ण माताजी तुमगेल टीमान भारी चंद कोण 1,01,000 स्पीड आरी एक ट्यूनर मिळालं असं भारी लायक झालं माताजी मस्त मस्त धन्यवाद। अशी तुम्ही केन्ना येऊन तुम्हाला सेवा दिवक म्हणून रिक्वेस्ट करता। हरे बोल। हरे कृष्ण माताजी। आता आम्ही 8 चॅप्टरावरच्या अक्षर परब्रह्म योग या म्हणच्या त्याची माया अरविंद मल्ल्या माताजी आणि तांगेल टीम ओव्हर टू यू माताजी। हरे कृष्ण। हरे कृष्ण। 8वा अध्याय अक्षर ब्रह्म योग पठण करो कहते असते 1 to 7 सुमित्रा महाले माताजी, 8 to 12 अनुपमा नायक माताजी, 13 to 17 शैला प्रभु माताजी, 18 to 22 गंगा कुडवा माताजी, 23 to 27 गीता नायक माताजी, 28 हाव सांगते असा। हरे कृष्ण। ओव्हर टू सुमित्रा महाले माताजी। ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षर ब्रह्म योगः। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञकथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गकर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्
अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः। हरे कृष्णा। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं यातु पार्थानुचिन्तयम् कविं पुराणम् अनुशासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्तदातारम् अचिन्तरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्ता युक्तो योगबलेन चैव गुरोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदि चन्तो ब्रह्मचर्यं तरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरथी निरुद्ध च मूर्ध्यादायात्मनः प्राणम् आस्थितो योगधारणम्। हरे कृष्णा। हरे कृष्ण। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामम् अनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः। हरे कृष्ण। हरे कृष्ण। अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्र्यागमे प्रणीते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं। हरे कृष्ण। हरे कृष्ण। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः
नैते स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। हरे कृष्णा। हरे कृष्णा। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। कृष्णार्पणमस्तु। हरे कृष्णा. सर्व माताजीने भारी चंद करून पठण केलेलं असा. सुमित्रा महाले माताजी, अनुपमा नायक माताजी, शैला प्रभू माताजी, गंगा कडवा माताजी, गीता नायक माताजी सर्वांक मेगेले अनंत अनंत धन्यवाद. हे आमका अवकाश दिलेक भागवत पुराण कोंकणीक अनंत अनंत धन्यवाद. हरे कृष्णा. हरे कृष्णा माताजी. भारी चंद झालं तुमगेल चॅप्टर. राजाराम भारी चंद कोण मिळालंस माताजी. अनंत अनंत धन्यवाद. अशी तुम्ही टीम घेऊन येऊ का म्हणून हांव रिक्वेस्ट करता. हरे कृष्णा. आता आम्ही 9th चॅप्टर वचा. 9th चॅप्टर म्हणच्या इतिहासाची रामकृष्ण प्रभुजी आणि तांगेल टीम. ओवर टू प्रभुजी. हरे कृष्णा. हरे राजविद्या कृष्णा. राजगुरू. 9th चॅप्टर हांव हे करता, एंकरिंग करता. राजविद्या राजयोग गुह्य योग 9th चॅप्टर सांगच्या येतं असची. व्यंकटेश प्रभू, शैला माताजी श्लोक 1 to 4, मारुती प्रभू, प्रीती माताजी श्लोक 5 to 8, श्वेता माताजी श्लोक 9 and 10, दिव्या माताजी श्लोक 11 and 12, निर्मला माताजी सुरेश प्रभू श्लोक 13 to 16, राधिका माताजी श्लोक 17 and 18, शशिकला माताजी श्लोक 19 and 20, विष्णु प्रभू श्लोक 21 and 22, देवकी माताजी आणि राधिका माताजी श्लोक 23 to 26, सूर्यकला माताजी श्लोक 27 and 28, सुरेखा माताजी श्लोक 29 and 30, वीणा माताजी श्लोक 31 and 32, आणि हा लास्ट 33 and 34 श्लोक सांगता असा. ओके, अण्णा स्टार्ट. ओम श्री परमात्मने नमः. आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रतिगच्छति. अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः. श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्. राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्. अश्रद्धाना पुरुषा धर्मास्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि. मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः. हरे कृष्णा. मारुती प्रभू.
आणि कंटिन्यू कर. न 6 to 8, 5 to 8, 8. न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृत्र च भूतस्थो ममात्मा भूतभावनः यथाकशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्यानित्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्. प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नं प्रकृते अवशं प्रकृतेर्वशात्. हरे कृष्णा. हरे कृष्णा. न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते. हरे कृष्ण. हरे कृष्णा. अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम् मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता. हरे कृष्णा. हरे कृष्णा. मात्मानस्तु मा पार्थ देवीं प्रकृतिमाश्रिताः भजन्ति अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तस्य दृढवता नमस्यन्तस्य मां भक्त्वा नित्यं नित्ययुक्ता उपासते. हरे कृष्ण. हरे कृष्ण. ज्ञानाय ज्ञेन चापन्य यजन्त मामुपासते एकत्वेन प्रत्वेन बहुधा विश्वतोमुखम् अहं कर्तुः अहं यज्ञः स्वदा अहं औषधम् मंत्र अहम एव आज्यम अहम अग्नि अहम हूतम. हरे कृष्ण. हरे कृष्णा. पितामहस्य जगतो माता दाता पितामहा वेद्यं पवित्रमोंकार रुक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुतत् प्रभव प्रलयस्थानं निदानं बीजमव्ययम्. हरे कृष्ण. शशिकला माताजी. मंगला वार्ता श्लोक 19 आणि 20. 9th chapter श्लोक 19 and 20. हरे कृष्णा. तपाम्यहं वर्षं निगृह्णामुत्सजामि च अमृतं चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविद्यमां सोमपाः पूतपापा
यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यम् असाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान्. हरे कृष्ण. विष्णू प्रभू. बराबर. ते त्वं भूत्वा हरे कृष्ण. ಉರ್ತಾಲೆ ವಿಷ್ಣು ಪ್ರಭು. ಮಳೀಲಿ ಉರ್ತಾಲೆ लास्ट टाका येता गेले. विष्णू प्रभू कंटिन्यू कर. श्लोक 21 and 22. नेट प्रॉब्लेम असतल. उरताले उरो. ते त्वं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्य मर्त्युलोकं विशन्ति एवं त्रैधर्मम् अनुप्रपन्ना गतागतं काम कामा लभन्ते अनन्या चिन्तयन्तो माम् ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्. हरे कृष्ण. हरे कृष्ण. एप्यन्य देवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय युजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वं नातस्तस्त्यवन्ति ते. हरे कृष्ण. हरे कृष्णा. यान्ति देवव्रता देवा नित्यानान्ति पितृव्रतः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तु प्रहर्त मुष्यामि प्रयतात्मनः. हरे कृष्णा. हरे कृष्णा. यत करोषि यदश्नासि यजुर्दोषि ददासि यत पश्यासि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभाफलैरेवं मोक्षसे कर्मबन्धनम् संन्यासयोगयुक्तात्मा विभुक्ता मामुपैष्यसि. हरे कृष्णा. हरे कृष्णा. समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रिया ये भजन्ति तु मां भक्ता मयि ते पूजितेषु चाप्यहम् अपि चेत् दुराचरो भजते मामन्यभाक् सादरेव सन्मन्तव्य सम्यक् व्यसितो हि सा. हरे कृष्णा. तृप्तं भवति धर्मात्मा शश्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि शुपापयोनयः स्त्रियो वैश्चास्तथा शूद्रास्तेऽपि यान्ति पराङ्गतिम्. हरे कृष्ण. हरे कृष्णा. किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्म माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तेवम् आत्मानं मत्परायणाम्. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे
राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा. आमगेल 9th अध्याय सांगच्या आईले सगळे प्रभुजी आणि माताजी का मस्त मस्त धन्यवाद आणि आमका अपॉर्च्युनिटी दिलेले भागवत पुराण कोंकणी टीमाचे सगळे माताजी का दंडवत प्रणाम. हरे कृष्णा. हरे कृष्णा. मस्त मस्त धन्यवाद मता माताजी. मस्त जना तुम्ही घेऊन येताची नवे नवे जण दिसत असायचे आमका सकाळी शिकत असायचे म्हणून खुशी जाता. मस्त मस्त धन्यवाद माताजी. अशी तुम्ही मस्त जना घेऊन येऊ का म्हणून रिक्वेस्ट करता. हरे कृष्णा. आता आम्ही 10th चॅप्टर आणि 11th चॅप्टर रश्मी भट माताजी घेऊन येताची तांगेल टीमाक 10th चॅप्टर विभूती योग आणि 11th चॅप्टर विश्वरूप दर्शन योग त्यांनी रश्मी भट माताजी तांगेल टीम म्हणत असाची. ओव्हर टू यू माताजी. हरे कृष्णा. हरे कृष्णा. 10th ಚಾಪ್ಟರ್ ವಿಭೂತಿ ಯೋಗ ಸಂಗೀತ ಚರಡುವ ಆರ್ಯ ನಾಯಕ 1 to 5, ಆದ್ಯ ನಾಯಕ 6 to 10, ಪ್ರೇರಣಾ ಬೋರ್ಕರ್ 11 to 15, ಪ್ರಣಮ್ಯ ಬೋರ್ಕರ್ 16 to 20, ವೈಷ್ಣವಿ ಪೈ 21 ದಕ್ಕುನು 25, ರಚನಾ ಪೈ 26 ದಕ್ಕುನ್ 30, ಮಾನ್ವಿ ಪ್ರಭು 31 ದಕ್ಕುನ್ 35, ದೈವಿಕ್ ಶಣೆ 36 ದಕ್ಕುನ್ 42. ಆರ್ಯ ಸ್ಟಾರ್ಟ್ ಕರಮ್ಮ. हरे कृष्णा. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ 10मोऽध्यायः विभूतियोगः. श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथिव्विदाः. हरे कृष्ण. हरे कृष्ण. महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मनसा जाता येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः. अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धा भावसमन्विताः मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते. हरे कृष्ण.
हरे कृष्ण प्रेरणा। हरे कृष्ण तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो आहुस्त्वामृषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासा स्वयं चैव ब्रवीषि मे सर्वमेतादृतं मन्ये यन्मानं वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देव न दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्यह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वां व्याप्य तिष्ठसि कथं विद्यमहं योगिन् त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवान् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथाय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशया स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च हरे कृष्ण हरे कृष्ण आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणामनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षिणां भृगुरहं गिरामस्म्यैकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः हरे कृष्ण अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् व्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां हरे कृष्ण हरे कृष्ण पवनपवतामस्मि रामशस्त्रावृतामहं जषाणां मकरश्चास्मि स्रोतसामस्मि जानवी सर्गाणामादिनन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामसिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः मृत्युसर्वहरश्चाहं
उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नाम् गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः। हरे कृष्ण। हरे कृष्ण। द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं जैवास्मि गुह्यनां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमार्जुन न तदस्ति विना यत्स्यत् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवम् अथवा बहुनैतेन किं ज्ञातेन तव चार्जुन विष्टाभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण. హరే కృష్ణ. మస్తు చందుకొని సంగ్లా पुराचरडू आणि मस्त मस्त धन्यवाद अशीची येऊन तुम्ही साव दिवपा म्हणून हांव निमगून घेता. हरे कृष्ण. तशी आता 11th चॅप्टर विश्वरूप दर्शन योग सांगू येता आसाची रमा भट माताजी 1 to 5, शांता भट माताजी 6 to 10, सुचेता पै माता ज्योति भंडारकर माताजी 11 to 15, सुचेता पै माताजी 16 to 20, सौम्या नायक माताजी 21 दकुनु 25 ते राजकिरण शणे प्रभुजी जॉइन आजी तशी जाऊन दैविक शणे सांगता अस 26 दकुन 30, दिव्याकिनी माताजी 31 दकुनु 35, शुभा कामत माताजी 36 दकुन 40, प्रतिमा बोरकर माताजी 41 दकुन 45, दिव्या शणे माताजी 46 दकुन 55 ते. हरे कृष्ण. रमा भट माताजी तुम्ही सांगितनी. ओम श्री परमात्मने नमः. अथ एकादशोऽध्यायः. विश्वदर्शन योगो नाम विश्वरूप. अर्जुन उवाच मदनग्रहाय परमं गुह्यमध्यात्मसन्नितं यत्त्वयोक्तं वचस्तेन मोहयं विगतो मम भवाप्ययि भूतानां सुतो विस्तरशो मया तत्त्वकमलपत्राक्षं महात्म्यम् अपि चाव्ययम् एवमेतथा तत्त्वम् आत्मानं पुरमेश्वर सुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम. मन्यसे इति तच्चक्रं मया दृष्टिमिति प्रभो ओगेश्वर ततो मे त्वं दर्शयात्मात्मन् अव्ययम्. श्री भगवान् उवाच पश्यते पार्थ रूपाणि
शतशोथ सहस्रशः नाना विधानि दिव्यानि नाना वर्णाकृतीनि च पश्यादित्यान् वसून् रुद्र अश्विनौ मरुतस्तथा बहून्य दृष्टपूर्वाणि पश्चाचर्याणि भारत एकस्तं जगत्कृष्टं पश्चाद्य सचराचरं मम देहे गुडाकेश यच्चा न द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनन्येव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेक उद्यतायुधम् हरे कृष्ण हरे कृष्ण दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासास्तस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरो मा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं रशिंश सर्वानुरगांश दिव्यान् हरे कृष्ण हरे कृष्ण अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तमी वीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् हरे कृष्ण हरे कृष्ण अमीहि त्वां सुरसङ्घा विशन्ति केचित् पीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभःस्पृशं दीप्तमनेकवर्णं त्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा
धृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास। हरे कृष्ण। हरे कृष्ण। अमी चत्वा धृतराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहस्मादीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाण विशन्ते दंष्ट्रकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णतेरुत्तमङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तमामि नरलोकवीरा विशन्ति वक्त्रण्य विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसे ग्रसमान समन्तात् लोकान् समग्रान् वदनैर्ज्वलब्धिः तेजोभिरापूर्णजगत्समग्रम् भासस्तवोग्राः प्रतपन्ति विष्णो। हरे कृष्ण। हरे कृष्ण। आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत्प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठ युध्यस्व जेतासि रणे सपत्नान्। सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य। हरे कृष्ण। हरे कृष्ण। अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्ते अनन्तदेवीश जगन्निवास त्वमक्षरं सदसत्त्वपरं यत् त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादतः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं स्वरं समाप्नोषि ततोऽसि सर्वः। हरे कृष्ण। हरे कृष्ण।
सखेति मत्वा प्रसदं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रयेण वापि यच्चावः सा तमस्कृततोऽसि विहारशय्यासनभोजनेषु एकोतव्याप्याच्युत तत्समक्षं रक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरो गरीयान् नमो नमस्त्याभ्यधिका कुतोऽन्यो लोकत्रयेऽप्यप्रतिमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मीड्यं पितेव पुत्रस्य सखेव सुख्युः प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रवर्तितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास ओम श्री कृष्णार्पणमस्तु। द्वेषणे माताजी सांगा तुम्ही. दिव्या सांग. माईक ऑफ केला आपला. अनम्यूट कर. हरे कृष्ण. हरे ऐकत्वा कृष्ण. वै वै. किरीटिनं गदीनं चक्रहस्तं इच्छा द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते. श्रीभगवान् उवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेद यज्ञाध्ययर्नेर्न दानै न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नरलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृग्ज्ञमेदम् व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य. संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा. अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः. श्रीभगवान् उवाच सुदुर्दर्शम् इदं रूपं दृष्टवानसि यत् मम देवाः अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न तेजया शक्यम् एवं विद द्रष्टुं दृष्टवान् असि मां यथा भक्त्या तु अनन्यया शक्यः अहम् एवं विदः अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मकृत् मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः सः माम् एति पाण्डवः. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नामैकदशोऽध्यायः. हरि ओम तत्सत्. हरि ओम तत्सत्. हरि श्रीकृष्णार्पणमस्तु. हरे कृष्ण. हरे कृष्ण. राजन माताजीनी चंदुकोन संगीलस 12 अध्याय 11th chapter
हरे कृष्ण मस्त मस्त धन्यवाद अशी येऊन तुमगे साव दिव का म्हणून हांव निमगून घेता आणि भागवत पुराण कोंकणी तांकां मस्त मस्त धन्यवाद दिता आमकां एक सेव करू अवकाश दिला लेका हरे कृष्ण माताजी हरे कृष्णा रश्मी भट माताजी भारी लायक कशी तुम्ही दोन्ही टीम सगळ्यांनी भारी चंद कोण मिळत असा तुम्ही अशी चिकत नाही तुमगे टीम घेऊन येऊ का म्हणून रिक्वेस्ट करता चिरडवाने भारी चंद कोण मिळालंच माताजी मस्त मस्त धन्यवाद हरे कृष्ण आता 12 अध्याय भक्ती योग या मुंच्या तसची रामकृष्ण प्रभू आणि तांगेल टीम ओव्हर टू यू प्रभूजी हरे कृष्ण हरे कृष्णा अश्विता स्टार्ट कर ओके हरे कृष्ण सर्वांकांगेर दंडवत प्रणाम आणि भैमी एकादशीचे शुभाशय आम्ही आजी चॅप्टर 12 पठन करच्या आयलेची चॅप्टर 12 पठन करच्या येतले भक्तींची रसवी 1 and 2 भक्त तेजस and भक्त श्रेयस 3 to 5 भक्त सोहम 6 and 7 भक्ति निशा 8 and 9 भक्त चरण भक्ति रचना 10 to 13 भक्ति अदिति 14 and 15 भक्त क्षितिज and भक्त कौशिक 16 to 18 भक्ति अनुराधा मळहाऊ 19 and 20 चिरस्वी स्टार्ट कर हरे कृष्ण वसुदेवसुतं देवं कौसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते येषां यच्छनमव्युक्तं तेषां के योगवित्तमः श्रीभगवानुवाच मय्यावेश मनो ये मां नित्ययुक्तोपासते श्रद्धया परयोपेतां ते मे युक्ततमामतः हरे कृष्ण हेत्वक्षरपनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचित्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धया ते पापुंवन्ति मामेव सर्वभूतहिते रता क्लेशोऽधिकतरस्तेषाम् अव्यक्तं सप्तचेतस अव्यक्ता हि गतिर्दुःखं देहवृद्धिरवाप्यते हरे कृष्ण हरे कृष्ण ये तु सर्वाणि कर्माणि मयि संन्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धार्त मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसाम् हरे कृष्ण हरे कृष्ण मय्येव मन आदस्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय हरे कृष्ण हरे कृष्ण अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव मदार्थम् अपि कर्माणि कुर्वान् सिद्धिम् अवाप्स्यसि अतैतदप्यशक्तोषि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यात्मात्मवान् श्रेयो हि ज्ञानमभ्यासाज्
ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागश्चान्तिरनन्तरम् अद्वेष्ट सर्वभूतानां मैत्रः करुणा एव च निर्ममो निरहङ्कारः समदुःखसुखशमी। हरे कृष्ण। हरे कृष्ण। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। हरे कृष्ण। हरे कृष्ण। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। हरे कृष्ण। हरे कृष्ण। यो न वृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यं स मे प्रियः सम्रशत्रौ च मित्रे च तथा मानापरमानयोः शीतोष्णं सुखदुःखेषु मम संगविवर्जितम्। हरे कृष्ण। हरे कृष्ण। तुल्य निन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमति भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदानामत्परमा भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोग नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। श्री कृष्णार्पणमस्तु। आजी सर्वांनी चंदकोरनु पठन केलाय म्हणून लेखता आमगेल कसले चूक आशित असल्यारी क्षमोर आज पठन केलेले भक्तींची रसवी भक्त तेजस आणि श्रेयस भक्त सोहम भक्ती निशा भक्त चरण आणि भक्तीन रचना भक्तीन अदिती भक्त क्षितिज आणि भक्त कौशिक आणि हाऊ सर्वांक बरे करो म्हणून देवा लेगी आणि गुरु महाराजा लेगी मागता। आज आमका हे चॅप्टर पठन करच्या दिल्लीले भागवत पुराण कोकणी टीम लीडर्स माताजीक आमगेल सादर आणि दंडवत प्रणाम। सर्व माताजी आणि सर्व प्रभुजीक दंडवत प्रणाम। हरे कृष्ण। दंडवत प्रणाम देवा. कितले चंद कोनो अँकरिंग केलं तू भारी चंद कोनो केलं. मस्त खुशी झाली. भारी अशी एकदम ऐकता रावया म्हणून दिसता. भारी चंद कोनो कॉन्फिडेंटली केलेलं असं. अशीची तुम्ही केन्नाय येव का सेव देव का तुम्ही टाइम काण येव का म्हणून हांव रिक्वेस्ट करता. पुरा शिरडोन भारी चंद कोनो 1 लाख मेळ्ळेले असं. मस्त मस्त खुशी जाली. मस्त मस्त धन्यवाद प्रभुजी. तुम्ही चिरडो आके मस्त वैर हाडत असची अनंत अनंत धन्यवाद. आयचे हरे कृष्ण. हरे कृष्ण. आयचे आमगेले 12 अध्याय पारायण जालेले आसा. 13 अध्याया वचपेश फुडें हांव थोडे अनाउन्समेंट करता. भारती माताजीन ऑलरेडी केलेले आसा. सगळ्यांक गोत असल्या म्हणकेची सोमारा बुधवारा शुक्रारा 8:30 गंट्याक बेसिक्स ऑफ भगवद्गीता हे सेशन चालू आसा. फाल्याक टॉपिक आसा इंडिव्हिज्युअल अँड कलेक्टिव्ह कर्मा. स्पीकर आसाची हरग्रेस रजप्रेमी माताजी. सगळ्यांनी अटेंड करता म्हणून हांव रिक्वेस्ट करता. 8:15 सुरू जाता भगवद्गीता पारायण आसता. सेशन 8:30.
तशी आयतारा सकाळांक तसल्या म्हणजे 6:30 घंट्याच्या 5 सेशन असता. आज कसले तुम्ही कॉन्टॅक्ट डिटेल्स जावं जाल्यार तुम्ही शिल्पा हेगडे माताजी कॉन्टॅक्ट करयता. तशीच शनिवाराचे श्रीला प्रभुपाद लीलामृत सेशन चालू आसा 7:30 घंट्याक. कोणाक प्रभुपाद कीर्तन्स जेव्हा अँकरिंग करचे असल्यार ह्या सेशनांतू तुम्ही राजेश्वरी राव माताजी हांगा कॉन्टॅक्ट करयता. नेक्स्ट एकादशी आसा विजया एकादशी 13 फेब्रुवारी शुक्रार येता 5:30 घंट्याक. अक्का तुमकां कोणाकय तुमकां डिसायड करचे असल्यार 1 to 6 हर ग्रेस विनोदावाणी माताजीक जो 7 to 12 चॅप्टर्स भारतीबाई माताजी जो 13 to 18 चॅप्टर्स म्हणचे असल्यार तुम्ही म्हाका कॉन्टॅक्ट करयता. नेक्स्ट वैष्णव भजन आसा भजन संध्या आसा 5 फेब्रुवारीक गुरुवार 8:30 घंट्याक. थीम आसा नित्यानंद त्रयोदशी स्पेशल. स्लॉट्स पुरा फिल जालेले आसा. आयकूच्याक सगळ्यांनी जॉईन करता म्हणून हांव रिक्वेस्ट करता. आता ओवर टू हर ग्रेस विनोदावाणी माताजी. ओवर टू माताजी. हरे कृष्ण. हरे कृष्ण माताजी. धन्यवाद प्रणाम. मस्त धन्यवाद. पूरा जनरल भारी चंद कोण पठण केल्या श्रवण करच्या भाग्य दिले. 1 to 12 चॅप्टर तनक मस्त धन्यवाद. नेक्स्ट आमगेला 13 चॅप्टर क्षेत्रज्ञ विभाग योग हेंगे रामकृष्ण प्रभुजी हंगे टीम माया कन्मळ म्हणके रामकृष्ण प्रभुजी तांणी हंगेला जनरेशनाची रडोवांक अँकरिंगाक हांका पुरा मुखार हरतसाची आमगे भगवत पुराण कोंकणी मुखारचे जनरेशनाक मस्त खुश येता प्रभुजी कराचे शिंची रडोवांक आता तुम्ही भय पुरा काढतसाची फेस करशाक. थँक्यू सो मच. ओवर टू यू प्रभुजी. 13 हरे कृष्ण. हरे कृष्ण. हरे कृष्ण. सगळ्यांक आयचे एकादशीचे शुभाशय. तशें आयचे आमगेले 13th चॅप्टर क्षेत्रज्ञ विभाग योग सांगचे इतिहासाची. उमेश प्रभुजी, उषा माताजी, श्रीनिती माताजी 1 ते 5, नलिनम्मा माताजी, मंगेश प्रभुजी, वनिता माताजी 6 ते 10, राजा प्रभुजी, राधिका माताजी 1 ते 14, माया माताजी, पांडुरंग प्रभुजी 15 ते 18, रूपा माताजी 19 आणि 20, सुरेखा माताजी 21 आणि 22, लोकेश प्रभुजी, वृद्धी माताजी 23 to 26, तशी जयेश प्रभुजी, जागृती माताजी 27 ते 29, अक्षता माताजी 30 आणि 31, तशी चंद्रिका ही सांगत असा 32 आणि 33, तशी हांव सांगत असा 34 आणि 35. हरे कृष्णा. ओवर टू यू मंगलका. हरे कृष्णा. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः. ओम श्री परमात्मने नमः. अथ त्रयोदशोऽध्यायः. क्षेत्रज्ञ विभाग योगः. अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रज्ञम् एव च एतद्वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेत्ति त्वं प्राहुः क्षेत्रज्ञ इति तद्विदः. हरे कृष्ण. हरे कृष्ण. क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम. तत्क्षेत्रं यच्च यादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिर्बिहुधा गीतं छन्दोभिर्विधैः पृथक् ब्रह्मसूत्रपदश्चैव हेतुर्मद्भिर्विनिश्चितैः. हरे कृष्ण. हरे कृष्ण. मंगेश स्टार्ट कर नलिनमा. महाभूतानि अहंकारो
बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं संगाश्चेतनाधृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्बित्व महिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रह इन्द्रियार्थेषु वैराग्य मनहंकार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। हरे कृष्ण। हरे कृष्ण। असक्तिरनभौवीक्षम् उत्तदारगृहादिषु नित्यं च समच्चित्त्वं मिष्टानिष्टोपपस्थिषु। हरे कृष्ण। अरे अनेकदा का मयि चानन्य मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा। हरे कृष्ण। ज्ञेयं यत्तत्र वक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। हरे कृष्ण। हरे कृष्ण। सर्वेन्द्रियाणां भासं सर्वेन्द्रिय विवर्जितम् आसक्तं सर्वभूतेभ्यश्चैव निर्गुणं गुणभोक्ष च बहिरन्तश्च भूतानां मचरं चरमेव च सूक्ष्मं तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तं मिदच्च स्थितं भूतभर्तृ च विज्ञेयं ग्रसिष्णुं प्रभविष्णु च ज्योतिषामपि तज्ज्योति स्तमस्सात् Come on, mute alert. हरे कृष्ण ऐक सांग सांग पुरा म्हणजे जाई नाही पहिलं तू आमगेली सांग म्यूट जाऊन शिले ऐकल ना तका सर्वेन्द्रियाणां भासं सर्वेन्द्रिय विवर्जितम् आसक्तं सर्वभ्रश्चैव निर्गुणं गुणभोक्ष च बहिरन्तश्च भूतानां मचरं चरमेव च सूक्ष्मत्वाम् विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तत् ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तत् ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विस्मितम्। हरे कृष्ण। हरे कृष्ण। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृतिसंभवान्। हरे कृष्णा। हरे कृष्णा। कार्यकारणकृतत्वे तु प्रकृतिरुच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते
पुरुष प्रकृतिस्थो हि भुंजे प्रकृती जान गुणान कारणम गुणसंगोस्य सदसद्यो निजन्मसु. हरे कृष्णा. हरे कृष्णा. उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहिस्मिन् पुरुषः परः. य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वार्थावर्तमानोऽपि न स भूयोऽभिजायते. ध्यानेनात्मानि पश्यन्ति केचित् आत्मान आत्मना अनेसाङ्गेन योगेन कर्मयोगेन च परे. अन्ये त्वेमजानन्तः श्रुत्वा नेभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणः. हरे कृष्णा. हरे कृष्णा. यावत् संजायते किंचित् सत्वं स्थावरजंगमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतवर्षभ. समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति. समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हीनस्त्यात्मनात्मानं ततो याति परां गतिं. हरे कृष्णा. अक्षता. हरे कृष्णा. प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानं कर्तारं स पश्यति. यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते. तदा अनादित्वान् निर्गुणत्वान् परमात्मायमव्ययः शरीरस्थोऽप्यन्तेय करोति न लिप्यते. हरे कृष्णा. हरे कृष्णा. यथा सर्वगतं संज्ञात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते. यथा प्रकाशयत्येकः कृत्स्नं लोकमिदं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत. हरे कृष्ण. हरे कृष्णा. क्षेत्र क्षेत्रज्ञयोरेवम् अंतरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम्. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्याय. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण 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 हरे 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 राम राम हरे हरे. हरे कृष्णा. आज आमगेले 13th चॅप्टर पठन करचा आयले. उषा माताजी, श्रीति माताजी, नल्लम्मा माताजी, मंगेश प्रभुजी, वनिता माताजी, राजा प्रभुजी, राधिका माताजी, माया माताजी, पांडुरंग प्रभुजी, रूपा माताजी, सुरेखा माताजी, लोकेश प्रभुजी, वृद्धी माताजी, जयेश प्रभुजी, जागृती माताजी, अक्षता माताजी, तशीची चंद्रिका आणि हांवें पठन केलें. आमी पठन करता कसरी चूक आशिल्ली आमकां क्षम बरो. तशें आमकां पठन करपाक चान्स दिल्ले भागवत पुराण कोंकणी टीम लिडर्स
विद्या पै माताजी, भारती पै माताजी, तशी माया माताजी सगळ्यांक आमगेले दंडवत प्रणाम. सर्वांक देव बरे कर म्हणून देवाला मागता. हरे कृष्णा. तशीच फाल्याक शुक्रार आमगेले हांगा मस्कत कृष्णा टेम्पला भितरी सत्यनारायण व्रत आसा आमचे गेले कुटुंबाचेले. तुम्ही सर्वांनी येवका म्हणून आम्ही मागताची. कोणाक येवचो जायन जाय थंच्याने देवाला पांय पडा. आम्ही हांगा तुम्ही सर्वांगे आरोग्य आयुष्य सगळ्या खातीर आम्ही देवाला मागताची. सर्वांक देव बरे करून देव बरे कर. हरे कृष्णा. हरे कृष्णा. मस्त मस्त धन्यवाद. आमगेल पूरा जण ते तुम्ही मागेच प्रभूजी. सो तशीच आमगेले भगवत पुराण कोंकणीचे प्लॅटफॉर्म आनीक लायक सुंदरी तिरवाड्डो म्हणून त्यावेळेस देवाला निमगून घेयाची. सो मस्त मस्त धन्यवाद. पूरा जण की आज कोण पुरा सेव केला तुमगे पुरा जन कुटुंबाच्या पूरा जनक चिरडोवांक व्हडलांक पूरा जनांक भगवत पुराण कोंकणी तर्फेन अशीच मुखार तनी सेव कंटिन्यू करूनची कृष्णा तांकां बुद्धी दिवका न्हू ताणें सेव करशाक. सो ताणें बुद्धी दिवका. सो तांगेल प्रेरणे निमित्त पुरा जन तशी तांगेल कंटिन्यू सेव करता पयची तांगेले हेच्या वचनाक कंटिन्यूअस पूरा जनाक भगवद्गीता 18 अध्याय बाय हाटे वचनाक कंटिन्यू करायचे तुम्ही पूरा जन फॅमिली तांकां. सो मस्त मस्त धन्यवाद. पुरा जनाक तुम्ही पुरा जन कॉर्डिनेटर्स तुम्ही इतले पूरा जनाक आपोवन हाडून तुम्ही तुमगेले इतले मेहनत करता. आम्ही काय ना जस्ट बसताचे आजकाल आमकां कसं काम ना कसं पुरा कॉर्डिनेटर्स घेता चॅप्टर्स. सो मस्त मस्त धन्यवाद. तुम्ही पूरा कॉर्डिनेटर्स सांगा भगवत पुराण कोंकणी तर्फे अशी मुखारी चंदार भरतराबाची भगवत पुराण त्यांनी इतले कोंकणी त्यांनी केल्या मेहनत तुम्ही पूरा जन उठ्ठ जावन तुम्ही कॉर्डिनेटर्स मुखार व्हरताची. सो तुमको पूरा जनाक आम्ही तकजनी धन्यवाद देता. सो भगवत पुराण कोंकणी तर्फे मस्त मस्त धन्यवाद. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण. सो आता मी 14 अध्यायाच्या गुणत्रय विभाग योग हे सांगू येतं असं 1 to 5 शरदी शानबागा, 6 to 10 शशीर शानबागा, 11 to 15 प्रत्युषाकिनी आणि 16 to 21 मंगलापै. हरे कृष्णा. शरदी शुरू कर बाबा. हरे कृष्णा. शरदी. हरे कृष्ण. श्री गुरुभ्यो नमः. अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः. श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञमुनयः सर्वे परंसितो गताः. इदं ज्ञानमुपास्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम्. सम्भवः सर्वभूतानां ततो भवति भारत. सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः. अहं बीजप्रदः पिता. सत्त्वं रजस्तम इति पुनः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्. हरे कृष्ण. हरे कृष्ण. तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम्. हरे कृष्णा. तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां. प्रमादालस्य निद्राभिः तन्निबध्नाति भारत. सत्त्वं सुखे संजयति रजः कर्मणि भारत. ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत. रजस्तमश्चाभिभूय सत्त्वं भवति भारत.
रजसत्वं तमश्चैव तमसत्वं रजस्तथा। हरे कृष्ण। हरे कृष्ण। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। हरे कृष्ण। हरे कृष्ण। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारां यथा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारा कथां चैतान् त्रीन् गुणानतिवर्तते। हरे कृष्ण। हरे कृष्ण. 21-27 कोणी सांगा तिला संकार्यालावी संगीत माताजी ॲबसेंट असायची सांगायला नेट इश्यूज म्हणून कोणाक सांगची इच्छा आसला म्हणून सांगितलं नाही म्हणजे मंगळा तू कंटिन्यू करूया. हरे कृष्ण. मंगळा तू कंटिन्यू कर मग 27 तनक. हाँ माताजी. श्री भगवान वाच प्रकाशं च प्रवृत्तिं च मोहमेव च पांडव न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुतिः तुल्यो मित्रारिपक्षयो सर्वारम्भा परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहं भृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखक्षैकान्तिकस्य च
ॐ तत्सदिति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण। हरे कृष्णा. भारीचंद कोण सांगला? शिशिर, शरदी, प्रत्युषा, मंगळा. मस्त मस्त थँक्स. मंगळा तू दोन्ही ह्या सांगला. माताजी ॲप्स नेट इश्यूज म्हणून मस्त मस्त धन्यवाद. शिष्य चिरडवानी भारीचंद कोण सांगला अशींची प्रति एकादशी याची तुम्ही तुमगे साव कंटिन्यू करका म्हणाव निमून घेता. सो भगवत पुराण कोंकणी तर्फे तुमका पुराज नका मनस्पूर्वक हांव धन्यवाद देता. हरे कृष्णा. सो आता आम्ही 15 अध्यायाच्या पुरुषोत्तम योग या सांगू येता असाची राजेश माहले आणि हांगेल टीम. हरे कृष्णा प्रभूजी, तुमचं स्वागत आहे. हरे कृष्ण. आज आमक दिले पंचमदशोध्याय 15वा अध्याय पुरुषोत्तम योग. बाळक आमकां खूब खुशी जाता कित्याक म्हळ्यार आमकां असली एकादशीक जय एकादशीक आमकां एका पुरुषोत्तम योग हेच एका आख्याना भितर आमकां एक पठन करचेक अवकाश मेळत आसा. धन्योस्मी. आज 1 to 5 सांगचे येत आसा साईराम, 6 to 10 स्वाती माताजी आणि 11 to 15 योगेशजी, 16 to 20 हांव सांगता. ओवर टू साईरामजी. हरे कृष्ण. अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः. श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधस्तूदं प्रशस्तातस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्याननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ये ततलोप्लपध्ये नान्तो न चादि न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गचित्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवर्ते प्रशस्ता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैव विमुक्ताः सुखदुःखशून्ये गच्छन्ति मूढा पदमव्ययं तत्. हरे कृष्ण. हरे कृष्ण. न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम. वांशो जीवलोके जीवभूत सनातनः मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीतैतानि संयाति वायुर्गन्धानि वासयात् स्तोत्र चक्षु स्पर्शनं मनश्चायं विषयानुसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. हरे कृष्ण. यथन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यथन्तोऽप्यकृतात्मानः नैनं पश्यन्त चेतसः
यदादित्यगतं तेज जगद्भासयथेऽखिलं यच्चन्द्रमसि यच्चग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारायाम्यहमोजसा पुष्णामि औषधिं सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमहोपहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। स्वामिमौ पुरुषो लोके सरक्षाक्षर एव च सरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तम पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्तव्य ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथित पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्व इद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सतम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। ओम दामोदराय विद्महे वासुदेवाय धीमहि तन्नो कृष्णः प्रचोदयात्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। आयचे आमगेले भगवद्गीता चांटा 15वा अध्याय साईराम जी, योगेश जी, स्वाती जी, भालीचंद्रकन संघ आमकां एक अवकाश आयचे एक कोंकणी पुराण आमकां एका ग्रुपान आमकां अवकाश दिल्याक अनंत आनी आमकां एक कमेण समयाक आमकां त्या वेळाक उडगास करच्याक भारी सहाय्य करतात। आज एक आसा मुखालची एकादशी आसा ती एक कंटिन्युअसली एक सरपळी दवरलात ते म्हाका खूब खुशी दिसता। अनंतर तो माताजीक हांव धन्यवाद करता। हरे कृष्ण प्रभुजी। हांव त्या वेळार सांगल्या म्हणजे तुमगे पुरा कॉर्डिनेटर जाले संयोगा निमित्त आमगेल्या हे पारायणाचे दार चलता सो अशींची तुमी ते कंटिन्यू कराची तुमगे सेवा तुमगे पुरा सेवाधारी नाजी भारी चंद कोण सांगला अशी तुमगेले पारायण करची हे कंटिन्यू कराची म्हणून हांव निमगून घेता। सो भगवत पुराण कोंकणी तर्फेन तुमगे साव कंटिन्यू करता म्हणून तुमकां पुरा जणांक भगवत पुराण कोंकणी तर्फेन हांव मस्त मला पूर्ण धन्यवाद दिता। हरे कृष्ण प्रभुजी। नेक्स्ट आता 16 अध्याय आणि 17 अध्याय दैवासुर संपद विभाग व नक्षत्रात्र विभाग या 2 चॅप्टर घेऊन येत तसची। हरे कृष्ण मुद्रा मंदाकिनी माताजी। हरे कृष्ण माताजी, दंडवत प्रणाम। हरे कृष्ण माताजी, दंडवत प्रणाम माताजी। हरे कृष्ण सकारात्मक भैमी एकादशी स्वागत असा। आता 16 चॅप्टर दैवासुर संपद विभाग योग संगू येत असती। पूर्णिमा शने माताजी 1 to 5, शोभाकिनी माताजी 6 to 10, कल्पना राव माताजी 11 to 15, पूनम किनी माताजी 16 to 20, मधुप्रिया शने माताजी 21 to 24। तशींची चॅप्टर 17 श्रद्धा विभाग योग संगू येत असती। गायत्री कामात माताजी 1 to 5, सुजाता प्रभु 6 to 10, प्रिया किनी 11 to 15, मधुमती शने 16 to 20, गणेश शने आजी योचितायनी तंका सो तंगिलनी मगिन हाव सांगता लास्ट 21 to 28। हरे कृष्णा प्रणाम। स्टार्ट हरे करे कृष्ण पूनम पूर्णिमा माताजी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय।
ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वशं शुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेष्वलो लुप्त्वम् मार्दवम् ह्रीरचापलम् तेजक्षमाद्रति शौचम् अदोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव। हरे कृष्ण। हरे कृष्णा। हरे कृष्णा। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहा तुम्ही स्टार्ट करा कल्पना माताजी। हाँ। हरे कृष्ण। हरे कृष्ण। चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। हरे कृष्ण। हरे कृष्ण। अनेकचित्तविभ्रान्ता मोहजालसमावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विता यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयका तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् असुरिष्वेव योनिषु असुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। हरे कृष्ण। हरे कृष्ण। त्रिविधं नरकास्येदं द्वारं न
मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तकौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्तथो याति परां गतिम् यः शस्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभाग योगो नाम षोडशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते षड्वयान्विताः तेषां निष्ठां तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। हरे कृष्ण। हरे कृष्ण। कर्षयन्तर शरीरस्थं भूतग्राममश्चेतसः मां चैवान्त शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु। आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरारद्या आहारा सात्विकप्रियाः कट्वं लवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं ऊतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। हरे कृष्ण। हरे कृष्ण। अफलाकाङ्क्षभिर्यज्ञो विदिदिष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठतं यज्ञं विद्धि राजसम्। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। हरे कृष्णा। हरे कृष्ण। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम्।
मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। हरे कृष्ण। हरे कृष्ण। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते सत्कृतम् असत्कृतम् अवज्ञातं तत्तामसमुदाहृतम्। ओम तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्यदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो हि इह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा आज पठन केलेले पुराजनक पौर्णिमा माताजी, शोभा माताजी, कल्पना माताजी, पूनम माताजी, मधुप्रिया माताजी तुम्ही चॅप्टर 16 बाहेर चंदकोन सांगितलं असं पटापट सांगलाय तर सुपर जाऊन सांगला तुम्ही। तशी चॅप्टर 17 सांगितले गायत्री माताजी, सुजाता माताजी, प्रिया माताजी, मधुमाती माताजी मग सर्वांक अनंत अनंत धन्यवाद सांगता। हरे कृष्ण अशी देव मुखासून चलून देव करू देवाला मागता। हरे कृष्ण माताजी ओव्हर टू यू विनोदवाणी माताजी। हरे कृष्ण। हरे कृष्ण मांजाजी तुम्ही सांगला म्हणके पटापट सांगला ಈಗ ಬಗೆ ಜೊತೆ ಆಮೇಲೆ ಟೈಮಿಂಗ್ ಇಂಡಿಯಾದಲ್ಲಿ 9:30 म्हणता अयो 9:30 जल्ला तसे सो पुराजुना मला पक्षी सांगतात आपल्याला सो बगी यांचं सो भारी तुमगे टीम एक्सपर्ट जल्लींची सो तुमगेला गायडन्स आना सो ತಂಗೆला उत्साह तन्नी मेहनत तुमगेला मेहनत दोग जनाला सो मस्त मस्त धन्यवाद दाखिने मागिता ज्ञानाची राजला सो मस्त मस्त धन्यवाद अशी सारा तुम्ही कंटिन्यू करा तुमगे पूरा आजी पूरा जन भारी संत परवाचन भगवत पुराण कोंकणी तर्फे त्यांनी मनस्पूर्वक धन्यवाद देता। हरे कृष्ण। सो आता मी 18 अध्यायावरच्या मोक्ष संन्यास योग हे सांगू येतच 1 to 5 वनिता किनी माताजी, 6 to 10 कलावती अवधानी माताजी, 11 to 15 आरती प्रभु माताजी, 16 to 20 प्रमिला भट्ट माताजी, 21 to 25 सुमिता भट्ट माताजी, 26 to 30 सुपर्णा भट्ट माताजी, 31 to 35 विजया भट्ट माताजी, 36 to 40 संध्या ईश्वर माताजी, 41 to 45 देवकी कामत माताजी, 46 to 50 स्फूर्ति पै माताजी, 51 to 55 दिव्या कामत माताजी, 56 to 60 प्रज्ञा वागले माताजी, 61 to 66 रचना शर्मा माताजी, 67 to 72 सुषमा शने माताजी आणि 73 to 78 शांती शानभग माताजी। हरे कृष्णा वनिता माताजी तुम्ही शुरू करूया। हरे कृष्णा। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 18 मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याजन् दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याजमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र
त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। हरे कृष्ण। हरे कृष्ण। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमानिविष्टो मेधावी छिन्न संशयः। हरे कृष्ण। हरे कृष्ण। न हि देहव्रता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिष्ट्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधाश्च पृथक्वेष्टा दैवं चैवार्थ पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। हरे कृष्ण। हरे कृष्ण। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञातत् त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः रोचते गुणसाङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानो विद्धि सात्विकम्। हरे कृष्ण। पृथक्त्वेन तु यज्ञानं नानाभावन् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अथत्वार्थवदल्पञ्च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासन् तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। हरे कृष्ण। हरे कृष्ण। मुक्तसङ्गो न हौवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः
प्राकृतस्तब्धः षटो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदनृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। हरे कृष्ण। हरे कृष्ण। यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्यायया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेधा दुर्मेधा धृतिः सा पार्थ तामसी। हरे कृष्ण। हरे कृष्ण। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे अमृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदारतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। हरे कृष्णा। हरे कृष्ण। ब्राह्मण क्षत्रिय विशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। हरे कृष्ण। यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय
निष्ठा ज्ञानस्य या परा। हरे कृष्ण। हरे कृष्ण। बुद्ध्या विशुद्धाय युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयं त्यक्त्वा रागद्वेषवियुज्य च विविक्तसेवी लघ्वोषि यथा वा कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामक्रोधं परिग्रहं विमुच्य निर्माम शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। भक्त्या मामभिजानाति यावन् यश्चस्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। हरे कृष्ण माता जी, धन्यवाद। हरे कृष्ण। सर्वकर्मण्य अपि सदा कुर्वाणो मद्व्यापश्रया मत्प्रसादात् वाप्नोति शाश्वतपदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मच्चित्तं सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वम् अहङ्कारं न क्षोष्यसि विनङ्क्ष्यसि। यद् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसास्यस्ते प्रकृतिस्त्वं नियोक्ष्यति। स्वभावजेन कौन्तेय निबद्ध स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यावसोऽपि तत्। हरे कृष्ण। हरे कृष्ण। ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन्तर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानम् आख्यातं गुह्याद् गुह्यतरं मया विमृशैतत् अशेषेण यतेच्छसि तथा गुरो सर्वगुह्यतमं भूयः शृणु मे परमं वच। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। हरे कृष्ण। हरे कृष्ण। इदन्ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यन् न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्ते श्वभिधास्यति भक्तिं मया परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमन् धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः। श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतच्युतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। हरे कृष्ण। हरे कृष्ण। अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः
करिष्ये वचनं तव इत्यहं सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रोषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजसंस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण ಹರೇ ಕೃಷ್ಣ. ಮಸ್ತ್ ಧನ್ಯವಾದ. ಶಾಂತಿ ಶಾನ್ಭಾಗ್ ಮಾತಾಡಿ तुम्ही मागचे कृष्ण भारी चंद दिसतो. सो तकापळे आवड दिसता. मस्त धन्यवाद. मस्त थँक्स. मस्त धन्यवाद पुराजनक आठवड्या भारी चंद कोण एका मक्षे कंटिन्युअस तुम्ही मजेना कसने चुकीनाशी वनिता किनी माताजी कलावती अवधानी माताजी आरती प्रभू माताजी प्रमिळा भट माताजी सुमिता भट माताजी सुपर्णा भट माताजी विजया भट माताजी संध्या ईश्वर माताजी देवकी कामत माताजी स्फूर्तिपै माताजी दिव्या कामत माताजी प्रज्ञा वागले माताजी रचना शर्मा माताजी सुषमा शणे माताजी आणि शांती शानबाग माताजी प्रति एकादशी का चुक्कनशी तुम्ही पुराजन येताची असं प्रत्येक एकादशीका घेतलं आता चलतस पारायण गेले सो चुक्कन अशी येतच सो अशींची तुमगे साव तुम्ही कंटिन्यू मुखार करायची अशींची तुमगेला तुमगे यांत निमित्त आम्ही आमका एक श्रवण करच्या तुम्ही भागी दिताची सो भगवत पुराण कोंकणी तर्फेने तुमका पूरा जनाक मस्त मनस्पूर्वक हांव धन्यवाद देता. हरे कृष्ण. सो आज आमगेला आयची पारायण चलना सो नेक्स्ट उपास मिळूया आम्ही नेक्स्ट एकादशी का. so, हरे कृष्ण. किशोर माताजी हरे कृष्ण. हा उल्लोच ऐकत असो माताजी. माताजी क्लियर असं. हरे कृष्ण. सगळ्यांके मस्त धन्यवाद आईचे पारायण अंतू भाग्य येतील आणि विनोदवाणी माताजी भारती पै माताजी आणि माया नायक माताजी तुमका अनंत धन्यवाद. कन्सिस्टेंटली या भगवद्गीता संपूर्ण पारायण एकादशी वेळारी मुखार वर्तासची थँक्यू व्हेरी मच. आणि फाई वराह द्वादशी देवान कृष्णान वराह रूप जावन प्रकट जलला दिवसू. सो ताजे फास्टिंग आजीची सकाळी आम्ही अर्ध दिवस फुल फास्टिंग केलेलं आसा. आणि ताज पराक नित्यानंद त्रयोदशी अर्ध दिवस उपास असता 12 गंटे ताई. सो नित्यानंद त्रयोदशी नित्यानंद प्रभू कोण म्हळारी बलरामूची केन्ना कृष्णान चैतन्य महाप्रभू जावन या भौतिक जगतांत आयलींच की तेन्ना बलराम नित्यानंद प्रभू जावन येता. सो तांगेल्या दिव्य जावन प्रकट जलल दिवसू. सो आणि आईच्या या एकादशीचे महात्म्य ऐकला म्हणून लेखता तुम्ही सगळ्यांनी ऐकला व ग्रुपात घाललेलं आसा. आमची गेल्यान तुची सुष्मिता सखी माताजीन आमकां दिलेलं आसा.
भगवत एकादशी महात्म्य ऐकयाची ऐकन जलारी तंतू तुम्ही पळयत की कशी माल्यवान आणि पुष्पवती म्हळ्यालांक इंद्राला दकून शाप मेळणूत आणि पिशाशी योनींतू जन्म घेताची त्या पिशाशी योनीन तांकां कितले कष्ट असता आणि तांकां दकून कशी तांकां मुक्ती मेळटा म्हळ्यार या एकादशी कोरन कशी तांकां मुक्ती मेळटा म्हळ्यार आयचे एकादशी महात्म्यांतू ऐकयाची नैजलारी इस्कॉन डिझायटरींत वचून वाज्जियाची तेन्ना आमकां कळटा की ह्या एकादशीचे महत्व कितलें आसा म्हळ्यार जय एकादशीचे. सो मस्त मस्त धन्यवाद सगळ्यांक. थँक्यू व्हेरी मच. हरे कृष्णा. आणि नेक्स्ट एकादशीक आमी सकट मेळया. तशीच भगवद्गीतेचे क्लासेस जाता आसा, सो ताकाय तुम्ही सकट जॉईन जायाची म्हणून विनंती करता भागवत पुराण कोंकणी तर्फीन. हरे कृष्णा. थँक्यू व्हेरी मच. हरे कृष्णा माताजी. ओवर टू यू. हरे कृष्ण माताजी. मस्त मस्त धन्यवाद. भारतबाई माताजी, माया नाईक माताजी, आम्ही आता सेशन एंड करूया. वांछा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. अनंत कोटि वैष्णव वृंद की जय. शिला प्रभुपाद की जय. हरे कृष्णा.